अच्छा, कैल्योपनिषदि तु हृत्पुण्डरीकान्तरवर्तित्वेनैव परमेश्वरस्य उपासना विधीयत इति, न तत्र तदन्तरवर्ती आकाशान्तर्गतत्वेन तदुपासना विधानम् इति शङ्कावकाशोऽस्ति। हृत्पुण्डरीकान्तरवर्तित्वेनैव परमेश्वरस्य उपासना विधि, हृत्पुण्डरीकमध्यस्थं यद्वा बहिराकाशमध्यवर्ती परमेश्वरः न उपास्य, किन्तु तो कैवल्योपनिषद रीत्यापि परमेश्वरस्य एव उपासना विधीयते, तदन्तरवर्ती आकाशान्तर्गतत्वेन तदुपासना विधानं न भवति इत्येव अत्र राधान्तितम्। तस्मात् दहरपुण्डरीकवर्ती परमेश्वर इत्यत्रापि श्रुत्यन्तरानुरोधसत्वात् इह अपहत पाप्मत्वादि अन्वयस्वारस्यानुरोधेन धराकाशः परमेश्वर इत्यत्र न अनुपपत्तिरिति भावः। तो कैवल्योपनिषद रीत्या अपि एवमेव सिद्ध्यते यत् दहराकाश एव तदन्तरवर्ती आकाश अन्तर्गतत्वेन तदुपासना विधानं भवति इति शंका निराकृता। तस्मात् दहरपुण्डरीकवर्ती परमेश्वर इत्यत्रापि श्रुत्यन्तर अनुरोधसत्वात् इह अपहत पापत्वादि अन्वयस्य स्वारस्यानुरोधेन दहराकाशः परमेश्वर इत्यत्र नानुपपत्ति इति भावः। तो अत्र पूर्वपक्षः ननु इत्यस्मादारभ्य पूर्वपक्षः इत्यादि उपनिषदंतर इत्यादि शब्देन दिव्ये ब्रह्मपुरे ह्येष व्योमनि आत्मा प्रतिष्ठितः तस्यान्ते सुचिरं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम्। ये एकः अस्य पूर्वार्धं दिव्ये ब्रह्मपुरे ह्येष व्योमनि आत्मा प्रतिष्ठितः इति अन्यत्र अन्यत्र भवाश्रुतिः वर्तते, और द्वितीया श्रुतिः तस्यान्ते सुचिरं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं ऋक्परिशिष्टस्य महानारायणीय महानारायणीया श्रुतिः वर्तते। तस्य मध्ये वह्निशिखा अणिर्यूर्धा व्यवस्थिता तस्या शिखाया मध्ये परमात्मा व्यवस्थिता इति वाक्यान्तरं संगृह्यते। उभयो विरोधः विरोध इति विरोधः कुतस्मात् आगतः इति दहराकाशसत्त्वेन इति विरोध दहराकाशसत्त्वेन विरोध इति चेत् तत्रापि दहराकाश मध्यवर्ती न परमेश्वरः उपास्यः, किंतु दहराकाशे परमेश्वर धर्माणाम् अपहत पापत्वादीनां संबंध प्रतीतेः विरोधः क्वचित् दहराकाशः परमेश्वरः प्रतीयते क्वचित् तदन्तरवर्ती इति विरोधाद् अनिर्णयः प्राप्तः। तो काचित् श्रुतिः दहराकाशः काचित् उमासहायं तदुपासितव्यं तस्मिन्नन्तः तस्मिन् यदन्तस्तदुपासितव्यं, क्वचित् दहराकाश एव इति विरोधः प्राप्यते। एवं सदि प्रसिद्धो असिद्धो विरोधः। तत्र विरोध व्यावर्तनाय अग्रे युक्तिः दीयते। दहरोऽस्मिन् अन्तरावकाशः तस्मिन् यदन्तस्तन् तदन्वेष्टव्यं दहराकाश मध्यवर्तिनः परमेश्वरस्य उपास्यत्व प्रतिषेधात् इति समाधत्ते तत्र अपि अविरोधः विरोध इति चेत् तत्रापि दहराकाश मध्यवर्ती न परमेश्वरः उपास्यः, किन्तु दहराकाशे परमेश्वर धर्माणाम् अपहत पापत्वादीनां संबंध प्रतीतेः दहराकाशत्वम् अपि चिदंबर रूपत्वम् एव। दहराकाशत्वं यथा कचित् भूताकाशः तत्र भूताकाशस्य निराकरणं जातं, तत्र पंचम महाभूतः आकाशः तस्य निराकरणं कृते सति हृदयान्तरवर्ती तत्पञ्चम आकाशो अवकाशः इति वचनात् हृदयान्तर आकाशः हृत्पुण्डरीक मध्यस्थः आकाशः अपि भूताकाश एव इत्यपि पक्षः निराकृतः। तो इदानीं तत्रापि इति वचनेन तत्रापि इत्यनेन दहरपुण्डरीकान्तरवर्ती आकाशः किं भवति? चिदाकाशः, चिदंबरः। यद् चिद्गगनचन्द्रिका अस्माभिरधीयते सा एव चिद्गगनचन्द्रिका। अत्रापि दहरोऽस्मिन् अन्तराकाशः अस्मिन् तस्मिन् यदन्तस्तदन्वेष्टव्यम् इति दहराकाश मध्यवर्तिनः परमेश्वरस्य उपास्यत्व प्रतिषेधात् इति समाधत्ते तत्र अपि।
तर्हि अपहत पापत्वादि धर्मान्वयात् धैराकाशः परमेश्वर इति पूर्वोक्तं सर्वविरुद्ध इत्याशंक्य परिहरति। तो दहराकाशः अपहत पापत्वादि धर्माणां तत्र सम्यक् समन्वयः जायते, अतएव दहराकाशः परमेश्वरः इति सर्वं इति पूर्वोक्त तर्हि अच्छा ये अत्र पूर्वपक्षः वर्तते। तर्हि अपहत पापत्वादि धर्मान्वयात् दहराकाशः परमेश्वर इति पूर्वोक्ते पूर्वोक्तं सर्वं विरुध्येत इत्याशंक्य परिहरति, किन्तु इत्यादिना अत्र इदं चिन्त्यते कथं दहराकाशस्तदन्तरवर्ती च परमेश्वरः इति संगच्छति। स्वस्यैव स्वान्तरवर्तित्वं विरुद्धत्वात् अन्यो हि अन्यस्मिन् प्रतिष्ठित इति श्रुतेः। तत्र युक्त्या कश्चिदपि स्वयं स्वस्मिन् प्रतिष्ठितः न भवति। यदि दहराकाशान्तरवर्ती परमेश्वरः दहराकाशान्तरवर्ती दहराकाशात् तत्र भिन्नं स्यात्, तयोः शक्तिशिवत्वस्य शक्तिशक्तिमदरूपस्य रूपत्वस्य वा अभ्युपगमे विरोधो नास्ति इति चेत् सत्यं। तो तयोः नाम तत्र दहरान्तरवर्ती आकाशस्य और परमेश्वरयोः शक्तिशिवत्वस्य, अत्र आकाशे यद्यपि पूर्वं प्रोक्तं दहराकाश चिदाकाशे परमेश्वर एव स्वशक्ति उमा शक्ति शबलितः परमेश्वर इव दहराकाशे निवसति। तयोः शक्तिशिवत्वस्य शक्तिशक्ति मदरूपत्वस्य वा अभ्युपगमे विरोधो नास्ति इति यदि भवता उच्यते इति चेत् सत्यं। तथापि दहराकाश एव शिवरूपतया शक्तिरूपतया वा परमेश्वरः इति युक्तम्। तर्हि तु एवं वक्तव्यं यद् दहराकाश एव शिवरूपः शक्तिरूपः वा परमेश्वरः वा, अर्थात शिवशक्ति परमेश्वरस्य एव शिवशक्त्योः शिवयोः रूपत्वात् परमेश्वरस्य तद्धराकाश एव भवति एवं वक्तव्यम्। न तु तदन्तरवर्ती अपि परमेश्वरः न तु तदन्तरवर्ती अपि परमेश्वर इति तस्मिन् यदन्तस्तदन्वेष्टव्यं तद्वाव विजिज्ञासितव्यम् इत्येतदनन्तरं तं चेत् ब्रूयुः। यदि कश्चित् एवं विधां शङ्कां तं चेत् इदमस्मिन् ब्रह्मपुरे दगरं पुण्डरीकं भीष्मदगरो अस्मिन्नन्तराकाशः किं तत्र विद्यते यदन्वेष्टव्यम्। तस्मिन् यदन्तस्तदन्वेष्टव्यं तत्र तदन्तरवर्ती परमेश्वरः दहराकाश एव दहराकाश अन्तर्वर्ती किमपि नास्ति यस्य अन्वेषणं स्यात्। तो दहरे अस्मिन्नाकाशः किं तत्र विद्यते यदन्वेष्टव्यं यद्वाव विजिज्ञासितव्यम् इत्यन्ते वासिनां प्रश्नम् उद्भाव्य पूर्वमेव तत्र आचार्याः शिष्येण अत्र यदि शिष्यस्य समाधानं न जायते तो तं हेतुं पूर्वमेव परीक्ष्य शिष्येन किं पृष्टव्यम् इति पूर्वमेव विभाव्य स ब्रूयात् यावान् वा अयम् आकाश इति आचार्यस्य उत्तरम् उपक्रम्य उभे अस्मिन् इत्यादिना द्यावा पृथिव्यादिकस्यैव दहराकाशान्तरवर्तित्व प्रतिपादनात् अत्र अयं भाष्याभिप्रायः। तो तम ब्रूयात् श्रुतिरेव तत्र गुरुशिष्य संवाद रूपेण अत्र श्रुतिः प्रतिपादयति। स ब्रूयात् यावान् वा यदि शिष्यः एवं पृच्छेत तस्मिन् तदन्वेष्टव्यं तु तस्मिन् अन्तः तु आकाशस्य अन्तर्भूतं किमपि नास्ति। यत्किमपि स्यात् तस्य अन्तर्भूतम् आकाशः आपाततः भविष्यति एव। तो तत्र अन्वेषणाय किम् अवशिष्टम्। यदि शिष्येन एवं पृच्छते तस्य प्रश्नं पूर्वमेव विभाव्य आचार्यः ब्रवीति तस्य ब्रूयात् यावान् वा अयमाकाश इति आचार्यस्य उत्तरम् उपक्रम्य उभे अस्मिन् इत्यादि द्याव्या पृथिव्यादिकस्य एव दहराकाशान्तरवर्तित्व प्रतिपादनात्। यावान् इति पदं तत्र दहर विद्यायां प्रोक्तं। यावान् बहिष्ठं बहिरात् यावान्
ये किं भवति द्युभुवादिकं यत्किमपि ब्रह्माण्डजाते वर्तते तत्सर्वं हृदयाकाशेऽपि वर्तते। तो तस्मिन् तदुपासित तदन्वेष्टव्यम् इति रीत्या यत्किमपि बाह्ये यत् प्रपञ्चजातं बाह्याकाशे स्थूलाकाशे विद्यते तत्सर्वं हृदयाकाशे अपि वर्तते तदन्वेष्टव्यम् इति शिष्यं प्रति ब्रूयात्। अत्र अयं भाष्याभिप्रायः इदं प्रकरणं भाष्योपासना विधिपरम् इति सम्पूर्णं ये प्रथमाध्यायः स द्वितीयः तृतीयः पादः भवति स्पष्ट ब्रह्म लिंग विचारपरः। स्पष्ट ब्रह्मलिंग विचारे श्रुतिवाक्येभ्यः यत् स्पष्टतया न प्रतिपाद्यते तत्र भवति विचारः। तर्हि एवं तत्र एव विचारः आवश्यकम्। इदं प्रकरणं ब्रह्मोपासना विधिपरम् इति तावत् अभ्युपगन्तव्यम्। अथ यद् इदमस्मिन् ब्रह्मपुर इति उपक्रम्य तव तद्विधित्सावगमात् मध्ये तेषां सर्वेषु लोकेषु कामचारो भवति इति मुक्तेः फलत्वश्रवणात् उपसंहारे च तयो ऊर्ध्वं मायन् अमृतत्वमेति इति मुक्तिफलवर्णनात् धराकाशः परमेश्वरः इति अभ्युपगन्तव्यम्। ब्रह्मात्मश्रुति अपहत पाप्मत्वादि अन्वयानुरोधात् दहराकाशान्तरवर्ती अपि परमेश्वर इत्यभ्युपगन्तव्यम्। तो एवं परमेश्वर उपरि परमेश्वर एव दहरा आकाश एव परमाकाश एव परमेश्वरः इति पुरा प्रतिपादितं। तो अत्र उपसंहारे तयोर्ध्वम् ऊर्ध्वम् आयन् अमृतत्वमेति ऊर्ध्वम् आयन् अमृतत्वमेति इति मुक्तिफलवर्णनात् दहराकाशः परमेश्वर इत्यभ्युपगन्तव्यम्। ब्रह्मात्मश्रुति अवतपाप्मत्वादि अन्वयानुरोधात् दहराकाशान्तरवर्ती परमेश्वरः इत्यभ्युपगन्तव्यम्। तो दहराकाशान्तरवर्ती वर्ती अपि परमेश्वरः दहराकाश एव परमेश्वरः इति यावत्तु मुख्यः सिद्धान्तः दहराकाशान्तरवर्ती अपि परमेश्वरः इत्यभ्युपगन्तव्यम्। तदन्तरवर्ती विषयत्वाद् उपासनविधानस्य ये तदुपासितव्यं तदन्वेष्टव्यं तदुपासितव्यम् इत्यपि श्रुत्यन्तरे पाठः वर्तते, किन्तु अत्र वृदारण्यके तदन्वेष्टव्यम् इति पाठः वर्तते। दहराकाशान्तरवर्ती अपि परमेश्वर इत्यभ्युपगन्तव्यम्। एवम् अवश्याभ्युपगन्तव्यार्थतया अविरोधेनैव सन्दर्भो योजनीयः। तो तत्र भिन्नतया नाना प्रकारेण प्रतिपादने सति अपि अत्र मुख्यं किं प्रयोजनं भवति अवश्यमेव अवश्याभ्युपगन्तव्य अर्थतया। यः चेदवेदी तथ सत्यमस्ति न चेदिहा वेदीन् महती विनष्टिः। तो एवं श्रुत्या किं महता किं भवति कंठीरवेण प्रोक्तं यद ये गार्गीयेनम् अक्षरम् अविदित्वा अस्मात् लोकात् यः अविदित्वा अस्मात् लोकात् प्रैति सकृपणः। तो एवं आकाशस्य दहराकाशरूप अंतर्वर्ती परमेश्वरः वा दहराकाशस्य दहराकाश एव परमेश्वरः इति वा तत्र अवश्य उपासना अवश्य अभ्युपगन्तव्य अर्थतया अविरोधेनैव सन्दर्भो योजनीय। अत्र प्रयोजन गौरवात् तत्र सन्दर्भः अविरोधेनैव योजनीयः। तत्र क्वचित् तदन्वेष्टव्यं तदुपासितव्यं तत्र दहराकाश अंतर्वर्ती आकाश एव द्युभुवादि आधारत्वं वा सर्वाधारत्वं वा सर्वनियामकत्वम् इति भिन्नतया प्रतिपादनात् आकाशः अंतर्वर्ती हृदयाकाश दहराकाशान्तर्वर्ती परमेश्वरः दहराकाशस्य भौताकाशः तत्र चिदाकाश व्यतिरिक्तम् अन्यत् किमपि न भवति। यतो हि गौरवम् अस्य प्रयोजनम् अवश्यभ्युपगन्तव्यत्वात् अविरोधेनैव सन्दर्भो योजनीयः। बॉबी भट्ट जी अद्य नागतः। तद्योजना प्रकारस्तु दहराकाशान्तरवर्ती उपासना विधानानन्तरं दहराकाशे किं वर्तत इति प्रश्नः कृतः।
शिष्येन प्रश्नः किं कृतं यदहराकाशान्तरवर्ती अन्यत् किमपि नास्ति यदन्वेष्टव्यम्। प्रश्नः अत्र भवति दहराकाशान्तरवर्ती उपासना विधानानन्तरं दहराकाशे किं वर्तते इति योजनी उपासनायाः अनन्तरं तद् योजना प्रकारः दहराकाशान्तरवर्ती उपासना विधानानन्तरं दहराकाशे किं वर्तते इति प्रश्नः अत्र पुण्डरीकदहरत्वेनैव तदन्तर्गत आकाशस्य सूक्ष्मत्वसिद्धौ अपि अतिसूक्ष्मत्वसिद्ध्यर्थम् एव खलु आकाशेऽपि धरत्वविशेषणं कृतम्। सूक्ष्मत्वं तदन्तरगत दहरत्वेन पुण्डरीकस्य दहरत्वेन पुण्डरीकस्य पुण्डरीकवर्ती आकाशस्य सूक्ष्मत्वसिद्धं सूक्ष्मत्वं यद्यपि सिद्धं दहरान्तरवर्ती आकाशस्य तो तथापि अतिसूक्ष्मत्वसिद्ध्यर्थं यथा आगमिकाः अत्र पाशुपत आगमे क्वचित् व्योमवत् इति तत्र केवलम् उदाहरणम् एव वर्तते, किन्तु तन्त्रप्रक्रियायां स्थूल सूक्ष्म कारण तत्र परमाकाश चित्ताकाश चिदाकाशः परमाकाशः इति आहत्य पञ्चव्योमाम्बा उपास्यते। सा पञ्चव्योमाम्बा चित्शक्ति यत्पुरा प्रोक्तं परमेश्वर शवलिताः उमा उमा शवलितः परमेश्वरः परेश्वर एव चिदाकाशः तो स तु परमेश्वर रूप चिदाकाशे पञ्चविधा भवति। तत्र किं यो यो व्योमस्था व्योमगाम्बा व्योमचारिणी व्योम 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 व्योमेशी व्योमेशी और चिदाभास व्योमाम्बा इति आहत्य तंत्र प्रक्रियासु पंचानाम आसां वर्णनम् अस्माभिः चिदगगनचन्द्रिकायाम् अपि अधीयते। अत्र पुण्डरीकदहरत्वेन च जातं तत्र किं वर्तितुमर्हति इति शङ्कां मनसि निधाय उक्त सर्वानुवादः तदुत्तरे दहराकाशान्तरवर्ती उपास्यं तत्र सूक्ष्मेऽपि तत्र सूक्ष्मतरम् अतिसूक्ष्मम् एवं सूक्ष्म स्थूलाकाशः सूक्ष्माकाशः अतिसूक्ष्माकाशः इति त्रिभिरेव अत्र निर्वाहः कृतं मप्पय्यदीक्षितेन। किन्तु यावान् वा इत्यादिना पूर्वपक्षदर्शितया रीत्या तत्र हृदय सुशिर विशेषावच्छेदोपाधिकम् अतिसौक्ष्म्यं दृढीकृतम्। अत्र ईयसुन् अणोरणीयान् महतो महीयान् अत्र ईयसुन् इति प्रत्ययसन् एकस्मिन्नेव वस्तुनि अणीयस्त्वम् और महीयस्त्वम् तत्र न सिद्ध्यति, किन्तु अत एव तत्र सूक्ष्मतमम् इति उक्त्वा तस्मिन् सर्वं प्रतिष्ठितम् इत्यनेन महीयान् महता महीयत्वं प्रतिपादितम् और तस्यान्ते सुशिरं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं सुशिरं सूक्ष्मम् इति अणीयस्त्वम् अणीयान् अणोरणीयान् महतो महीयान् तस्मिन् सर्वं प्रतिष्ठितम्। यस्मिन् सर्वं प्रतिष्ठितं तत्तु सर्वम् अतिशेरते इति स्पष्टमेव। तस्य इदानीन्तनोपासक शरीरावच्छिन्ने दहराकाशे समाधानायुगात् च ये उपासक शरीरावच्छिन्ने दहराकाशे तत्र कुसूल और दधिपूर्ण घृत भाण्ड दृष्टान्तेभ्यः दृष्टान्तभिः सर्वं तत्र निराकृतम्। उपासक शरीरावच्छिन्न दहराकाशस्य सर्वविषय विरक्तस्य ब्रह्मानन्दैक प्रेप्सोः उपासकस्य अस्मिन् संदर्भे दहराकाशे सर्वविषय समाधान वर्णनेन यो हि यस्य इतः प्रैति इत्यादि संदर्भे दहरोपासनया तल्लाभ वर्णनेन च प्रयोजनाभावात् च। दहराकाशे यदिहास्ति यच्च नास्ति दहराकाश यद् किमपि मनसि संकल्प्यते पिता भ्राता स्वस्रा और ये किं किं भवति सृग चंदन वनिता इत्यादीनां यत् किमपि हृदये भाव्यते तत्सर्वम् उपतिष्ठते। एवं अस्य दहराकाश विद्यायाः दहर विद्यायाः फलं प्रोक्तं शास्त्रेषु। किन्तु दहराकाशे तदन्वेष्टव्यः तदुपासितव्यः इत्यादिभिः दहराकाशात् अतिसूक्ष्मे यः परमेश्वरः वर्तते सर्वभूतात् अन्तरात्मा तस्यैव उपासना। तो तस्य उपासनायां सर्वत्र निर्वण्यस्य एव तत्र उपास्तौ
अधिकारः स्वात्मा भेदेन अभ्युपगमे अधिकारः इति लिखति कः? ये सायणाचार्यः, नहीं, उब्बटाचार्य, उब्बट महीधरा, उब्बटेन पुरुषसूक्त तत्र टीकायाम् श्रीसूक्त अस्यापि ईशावास्योपनिषदपि निर्विण्णस्य एव सर्वत्र परमार्थे अधिकारः। तो अत्र भोगस्थान भोगोपकरण भोग्य जातम अविरक्तास्थायाम अवस्थायाम उपासकेन युगपद लब्धम चेत यावत् प्रेमास्पदं भवेत् तावत् प्रेमास्पदत्व योग्यं तदेतत् प्रेत्यः पुत्रात् प्रेयो वित्तात् प्रेयो अन्यस्मादिति श्रुत्यन्तरे तथैव प्रसिद्धम्। तो यद यदि यद यदत् यदत् यद यावान् वा इति वचनेन यत्किमपि बाह्याकाशे वर्तते तत् हृदयाकाशे अपि वर्तते, किन्तु यः निर्विण्णः अर्थात् यः सर्व विषय विरक्तः ब्रह्मानंदैक प्रेम प्रेपसोः ब्रह्मानंद व्यतिरिक्तं यस्य इतरेषु आनंदेषु अवरेषु यस्य किं नाम आसक्तिः नास्ति ततो निर्विण्णस्य एव ब्रह्म तत्र ये तदन्वेष तस्मिन् दहराकाशस्यभ्यन्तरे यद् वर्तते तत्र शिष्येन आशंकितं दहराकाश व्यतिरिक्ते तत्र किमपि नास्ति यदन्वेष्टव्यं। तो तत्र दहराकाशे निर्विण्णस्य एव यह दहराकाशे यत्किमपि वर्तते तेभ्यः सर्वेभ्यः यह निर्विण्णः यह केवलं ब्रह्मानन्दे परमा परम परमा परम प्रेमास्पदत्वं यस्य भवति ब्रह्मानन्दम् एव परम प्रेमास्पदत्वेन यह जानाति तस्यैव समाधानाय समाधान समाधान योगात् च सर्व विषय विरक्तस्य अस्मिन् संदर्भे दहराकाशे विषय समाधान वर्णनं वर्तते। तेन वर्णनेन यो हि अस्येतः प्रीति इत्यादि संदर्भे दहरोपासनया तल्लाभ वर्णनेन च प्रयोजनाभावात्। तो तस्य लाभस्य वर्णनं नास्ति। यत् अतीव निर्विण्णस्य यः अतीव निर्विण्णस्य एव तत्र यो हि अस्य इतः प्रीति स तत्र ज्ञानी जीवः तत्र उक्तं ज्ञानी जीवः रात्रौ अपि अर्घमण्डलं सुषुम्ना नाड्या निर्गत्य अर्घमण्डलं भित्त्वा ब्रह्मलोकं प्राप्नोति। यदि किंचित उपासना समुच्चयः अत्र न स्वीक्रियते तर्हि अस्य श्रीकण्ठभाष्यम् और तस्य शिवार्गमणि दीपिका सम्यक् अधिगन्तुं न शक्यते। तो अत्र यावत् प्रेमास्पदत्वं भवेत् तावत् प्रेमास्पदत्व योग्यम्। अत्र प्रेमास्पदत्वं परमप्रेमास्पदत्वम् इत्यनयोः भेदः स्पष्टतया अधिगन्तव्यः। तदेतत् प्रेयः पुत्रात् प्रेयो वित्तात् प्रेयो अन्यस्मादिति श्रुत्यन्तरे तथैव प्रसिद्धं निरतिशयानन्दरूपं ब्रह्म गौण्यावृत्या यावा पृथिव्यादि सर्वशब्दानंद सकल शब्द संदर्भे प्रतिपाद्यम् इति तदैव दहराकाशे समाहितम् इत्युच्यते। तस्मिन् सर्वं प्रतिष्ठितम् इति श्रुत्यन्तरे तदैव उच्यते। तत्र सर्वभोग्यजात सदृशतया सर्वशब्दोक्तं ब्रह्मैव तस्याः शिखाया मध्ये परमात्मा व्यवस्थित इत्युत्तरस्य स्पष्टीक्रियते। यह तो विनैव च तस्य तथा स्पष्टीकरणम् यदि सर्व विषय समुदाय सदृशं निर्तिशय प्रेमास्पदं किंचित वस्तु देहांतराकाशे समाहितं तदा वस्त्र अंतराकाशे समाहितं मृगमद कपूरादि ये वस्त्र भस्त्रिका कश्चित् पोटलिका सदृशं भवति। तो तस्य किंचित ये तस्य चालनेन ये सुरभिः सर्वत्र प्रसरति। वस्त्र भस्त्रिकायाः अभ्यन्तरे यत् मृगमद कर्पूरादि वस्त्र भस्त्रिकायां तत्सर्वं व्याप्नोति एवं वस्त्र भस्त्रिकायाम् एव देह एव समाहितं स्यात् इति मत्वा प्रश्नः। यथा वस्त्र भस्त्रिकायां यत् भवति तत्र वस्त्र भस्त्रिकातः बहिर्निर्गत्य शरीरं वस्त्र भस्त्रिकाम् एव तावत् संपूर्णं व्याप्नोति।
एवमेव वस्त्रभस्त्रिका सदृशं देह दहराकाशान्तरवर्ती यत्किमपि भवति सुरभि मृगमदकर्पूरादिकं तत्सर्वं सम्पूर्णं देहं व्याप्नोति और एवं देह एव समाहितं स्यात् इति मत्वा प्रश्नः। दहराकाशस्य परब्रह्मरूपत्वेन भूताकाशवैलक्षण्यात् दहराकाश एव तत्समाहितं न तु तदवच्छेदके देह इति उत्तरम्। शिवार्गमणि दीपिकाकारे और अत्र ये सर्वथा अस्माकं आगमशास्त्रं यथावत् स्पन्दशास्त्रं न स्वीक्रियते। स्पन्दशास्त्रेषु शरीरम् इन्द्रियाण्यात्मा पंचभूतानि सूक्ष्मता प्राणापानादिकं सर्वम् अहमेव चिदात्मकः यद्वा चैत्यमानेषु देहादिषु अपि चिदात्मैक्य प्रतिपत्त्यदाढ्यं जीवनमुक्तिः तदत्र न स्वीकृतम्। अत्र देहस्य दहराकाश यतो हि तत्र यदि स्वीक्रियते चेत् तर्हि दहराकाशस्य परब्रह्मरूपत्वेन भूताकाशवैलक्षण्यात् दहराकाश एव तत्समाहितं तत्र भूताकाशवैलक्षण्यं न सिद्ध्येत। यदि भूताकाशवैलक्षण्यं दहराकाशात् न सिद्ध्यति तो तर्हि तदवच्छेदके देह इत्युत्तरं। तत्र पुरा दृष्टान्तं दत्तं कुसूलदृष्टान्तेन। भग्ने कुसूले तदंतरवर्ती न्यस्तं संगृहीतम् अन्नादीनि अपि नश्यन्ति और तद्वत् दधिपूर्ण घटे भग्ने घटे दधिः अपि बहिः विशीर्यते। तो एवमेव हृदयान्तरदहरान्तर्गत आकाशः नष्टे देहे सर्वं नश्यति। तो तत्र लोकेतरगमनं ब्रह्म तत्र न सिद्ध्यति। तो तत्रापि दहराकाशान्तरवर्तिनोर्मध्ये कः शिवः कः च शिवा उभयथा वा उपपद्यते इति। तो एतावता ये वादिनः पूर्वपक्षस्य समीचीन तत्र सन्तोषः जातः तदवच्छेदके देह इत्युत्तरम्। अद्य बॉबीजी नागतः नैव स्वामी प्रणम्यन्ते स्वामी चरण नारायण। अद्य बॉबी ये कार्यवशात् गृहात् बहिरस्ति। अच्छा अच्छा। ननु दहराकाश तदन्तरवर्तिनोर्मध्ये कः शिवः का च शिवा उभयथा वा इति उपपद्यते। दहराकाशः परमाकाशरूपा चित्तशक्तिः तदन्तरवर्ती शिवः इति तावत् उपपद्यते। इदानीं शङ्का क्रियते दहराकाश तदन्तरवर्तिनोर्मध्ये कः शिवा का च शिवा दहराकाशः वा दहराकाशान्तरवर्ती वा शिवः दहराकाशः तदन्तरवर्ती शिवा वा दहरा शिवः वा शिवा वा दहराकाशः शिवः वा तदन्तरवर्ती यद्वा उभयोः शिवयोरेव दहराकाश तदन्तरवर्तित्वं वा इति त्रेधाया शङ्का क्रियते। दहराकाशः परमाकाशरूपा चित्शक्तिः तदन्तरवर्ती शिव इति तावत् उपपद्यते। तर्हि वह दहराकाशः परमाकाशरूपा परमाकाश एव भवति चिदाकाशः। चिदाकाशे चित्शक्तिः रूपिणी शिवा दहराकाशः परमाकाशरूपा चित्शक्तिः चित्शक्ति अंतरवर्ती शिवः इति तावत् उपपद्यते। को वेद निहितं गुहायां परमे व्योमन् कारणं तु ध्येयः सर्वैश्वर्य संपन्न सर्वैश्वर शम्भुराकाशमध्य इति श्रुतिषु यदि शिवध्याने तदन्तर्गत शिवस्थानत्वेन मंत्रशास्त्रेषु शिवासनत्वेन च तस्याः प्रसिद्धत्वात्। मंत्रशास्त्रे ये कामिकागमे मकुटागमादौ ये शिवस्य अभिषेकार्थं जलहरी वर्तते तस्मिन् अकार उकार मकार इत्यन्तर्वर्ती अर्धमात्रा इत्यादि रूपेण शक्तिः परिकल्प्यते। जलहरी शक्ति रूपा तस्य उपरि शिवः। तो अत्र अस्मिन् प्रसंगे हृदयाकाशान्तरवर्ती यः चिदंबरः चिदाकाशः तस्य शक्ति रूपत्वम् और तस्य उपरि तस्मिन् शिवः निहितः अर्थात तदन्तरवर्ती शिवः। एवं अत्र यतो हि आगमिकत्वात् तत्र आधाराधेयत्व कल्पनायां लौकिकः तर्कः न चलति। एवमेव तत्सर्वम् आगमवचनात् एव एवं
आसादनीय। दहराकाशः शिवः तदन्तरवर्ती वस्तु परमानंद रूपा शक्तिः इति अपि उपपद्यते। स एको ब्रह्मण आनन्दः आनन्दं ब्रह्मणो विद्वान् न बिभेति कुतश्चन इत्यादि श्रुतिषु तद्धर्मत्वेन तस्याः प्रसिद्धत्वात्। ये प्रसिद्धेश्च इत्यस्य तस्य तद्धर्मत्वेन ब्रह्मणः आनन्दरूपत्वात् और हृदयाकाशस्य प्रसिद्धत्वात् आकाश एव परमेश्वरः इति प्राक्तनानां त्रयाणां सूत्राणाम् उपोदबलकत्वेन चतुर्थं सूत्रं प्रवृत्तम्। अत्र अन्यतर पक्ष निर्णयेन उपासना प्रकारस्तु आनंदमय ब्रह्मोपासना प्रकारः इति संप्रदाय विद उपदेशात् अवगंतव्यः। उपासना प्रकारस्तु आनंदमय ब्रह्मोपासना प्रकारः। तत्र आनंद आकाश यद्येष आकाश आनंदं न स्यात् आकाशस्य आनंद पर्यायत्वेन स्वीकृतत्वात् तत्र आनंदं ब्रह्मणो विद्वान् यद्येष आकाश आनंदं न स्यात् इति संप्रदाय विद उपदेशात् एवमेव अवगम्यते यत् आनंदमय ब्रह्म उपासना प्रकार एव अत्र निर्दिष्टः। ननु दहरान्तरवर्ती नो शक्तिशिव रूपत्वे शिवशक्ति रूपत्वेव तयोरुभयोः अप्युपासनं विधातव्यं। कथं तदन्तरवर्ती एव उपासनं विधीयते। दहराकाश अंतरवर्ती शक्तिशिवरूपत्वे शिवशक्तिरूपत्वेन एव तयोः उभयोरुपासनं विधातव्यं। कथं यथा कैवल्योपनिषदि वर्तते उमा सहायं नीलकंठं प्रशांतं तो तदंतरवर्तिन एव उपासनं विधीयते। कथं तदंतरवर्तिन एव उपासनं विधीयते। आकाशांतरवर्ती आकाशे परमाकाशे शक्तिं शिवा त्वं परिकल्प्य तस्मिन् अभ्यन्तरे त्वं परिकल्प्य तो अस्य तत्र कल्पना गौरवात् तत्र तेन किं स्यत्स्यति। न च वाच्यं तस्मिन् यदन्तस्तदन्वेष्टव्यम् इत्युपासना विधिवाक्ये पुंडरीकान्तरवर्ती दहराकाशः अदहराकाशान्तरवर्ती यत्पदोक्तं चेत् उभयं तत्परामृष्टम् अन्वेष्टव्यम् इति विधीयते। एवं न वक्तव्यम्। तयोरुभयो अपि उपासनं विधातव्यं। तदन्तरवर्तिनः उपासनायाः किं प्रयोजनं। यदि एवं तस्मिन् यदन्तस्तदन्वेष्टव्यम् इति न वक्तव्यम् अस्य समाधाने तन्न भवति। पुंडरीकान्तरवर्ती दहराकाशान्तरवर्ती यत्पदोक्तं यत्तदुपासितव्यं यत्पदोक्तं च इति उभयं परामृष्टम् अन्वेष्टव्यम् इति विधीयते। तत्पदस्य दहराकाश तदन्तरवर्ती उभयपरत्वेपि तत्पदम् अत्र तदुपासितव्यं तदन्वेष्टव्यं। तत्पदस्य दहराकाशान्तरवर्ती उभयपरत्वेपि नपुंसकम् अनपुंसकैः अन्यतरस्याम् इस सूत्रम क्यों नपुंसकम् अनुपुंसकैः इस एकवच्च अशुद्धं लिखितं नपुंसकम् नपुंसकैः नपुंसक नैकवच्च नपुंसकम अनुपुंसकेन एक वै तथा एकवच्चानतरस्यामिति एकवच्च अस्य अन्यतरस्याम् जी एकवच्चान्यतरस्यामित्येव एकवच्चान्यतरस्याम् अनपुंसकेन सह समस्तं नपुंसकं शिष्यते तच्च विकल्पेन एकवद् भवति। अच्छा नपुंसकं वा स्यात् पुंसकं वा स्यात् तदैव तत्पदस्य वचनम् एकवचनमपि भवति। एकवचनं भवति। तत् यत्पदस्य नपुंसकत्वे यदि नपुंसकम् अनुपुंसकेन सहैव स्यात्
तो तत्र एकवच्च स्यात् अन्यतरस्यां वैकल्पिकेन अन्यतरस्यां नाम नपुंसक विकल्पेन वैकल्पिकेन नपुंसकैक शेषवती ऐकवचनस्य च उपपत्तेः नपुंसक शेषस्य नपुंसक शेषस्य एकवचनस्य च उपपत्तेः त्यदादिषु एकशेषस्य त्यदादीनि सर्वैर्नित्यम् इति परसूत्रेण कर्तव्यत्वात् तत्र च एकवद्भावानुवृत्त्यभावात् एकवच्चस्य अन्यतरस्याम् इति अत्र अस्य इत्यस्य नपुंसकसूत्रकृत एकशेषस्यैव अयम् एकवद् भाव इति एतद् अर्थत्वात् तस्मिन् यस्मिन् तस्मिन् यदन्तः तदन्वेष्टव्यम् अत्र उपासनाविधिवाक्ये यत् पदस्य उभयपरामर्शम् अर्थात् उभयलिङ्गपरामर्शात् परसूत्रेणैव कर्तव्यत्वात् तत्र चैकवद्भावानुवृत्त्यभावात् एकवच्चस्य अन्यतरस्याम् इति अत्रस्य इत्यस्य नपुंसकसूत्रकृता कृत एकशेषस्यैव उभय एव अयम् एकवद् भावः इत्येतद् अर्थत्वात् न च वाच्यं त्यदादिषु अनुपुंसकयोः नपुंसकशेषसिद्ध्यर्थं नपुंसकसूत्रस्य अपि भाव्यम् इति त्यदादिषु स च सा च ताौ इति स्त्रीपुंसयोः पुमैकशेषसिद्ध्यर्थं यत्र आगतः शिवशक्तिरूपत्वे तत्र शिवयोः इत्यस्मिन् पुल्लिङ्गं स्यात् नपुंसकं वा स्वम्पदा तत्र पुमान् स्त्रिया स्वम्पदा शिवा च शिवश्च इति शिवयोः पुल्लिङ्गयोः स्त्रिया सह उक्तः पुमान् एव शिष्यते स्त्रीपुंवच्च पुमान् स्त्रिया जी जी स्त्रीपुंसयोः पुमैकशेषसिद्ध्यर्थं स च तच्च ते सा च तच्च ते च इति नपुंसकानुपुंसकयोः नपुंसकशेषसिद्ध्यर्थं च त्यदादितः शेषे पुंनपुंसकतो लिङ्गवचनानि इति वार्तिककृता यत्नान्तरस्य कृतत्वात् यथा एकपदभावसिद्ध्यर्थं भाष्यवार्तिकादिषु यत्नान्तरदर्शनात् कथं तर्हि तंत्ररत्ने दधि मधु घृत धाना उदकं तण्डुलात् संसृष्टं प्राजापत्यम् इति चित्रैष्टिविधिवाक्ये दत्यादि प्रत्येकद्रव्यो यागगणः न तु संसृष्टैक द्रव्यो याग इति सिद्धान्तसिद्धये तत्पदं संसृष्टशब्दोक्तैक एकद्रव्यपरं न भवति किन्तु दध्यादि अनेकद्रव्यपरम् इति उक्त्वा दध्यादिषु तदिति पदं नपुंसक शेषैकवद्भावाभ्यां निर्व्यूढम् अथवा नपुंसकम् अनुपुंसक नैकवच्यास् अन्यतरस्याम् इति स्मरणात् नपुंसक अनुपुंसका अनेकाभिप्रायी युक्तमेव तदिति नपुंसकैकवचनम् ये मीमांसायाः दृष्टान्तं दत्तं चित्रेष्टिवाक्ये तो तत्र तंत्ररत्ने दधि मधु घृतं धाना दधिः भवति मधुः घृतं धाना उदकं तण्डुलं तण्डुलात् संसृष्टं प्राजापत्यम् इति चित्रेष्टि विधिवाक्ये दध्यादि प्रत्येकद्रव्यो यागगणाः न तु संसृष्ट एकद्रव्यपो यागः इति सिद्धान्तसिद्धये तत्पदं संसृष्ट शब्दोक्तैक एकद्रव्यपरं न भवति किन्तु दध्यात् अचये वार्तिककारस्य मतं अत्र समर्थ्यते किं रत्न वार्तिककारमतम् अस्य तन्त्ररत्न इति उदाहरणेन चित्रेष्टि विधिवाक्यात् ये अस्य
वातिकारमतम् अत्र समर्थ्यते। यदादिषु नपुंसका नपुंसकयोः नपुंसकशेषसिद्ध्यर्थं नपुंसकसूत्रस्य अविभाव्यम् यदादिषु च सा च ताउ इति सा च ताउ इति स्त्रीपुंसयोः पुमेकशेषसिद्ध्यर्थं स च ते च सा च तच्च इति ते नपुंसकानपुंसकयोः नपुंसकशेषसिद्ध्यर्थं च त्यदादितः शेषे नपुंसकतो लिङ्गवचनानि इति वार्तिककृता यत्नान्तरस्य कृतत्वात्। अस्य वार्तिके एवं न स्वीकृतम्। तथैकवद् भावसिद्ध्यर्थ भाष्यवार्तिकादिषु यत्नान्तरदर्शनात्। कथं तर्हि तन्त्ररत्ने एतेषां यागगणाः चित्रेष्टवाक्ये दधि दध्यादि प्रत्येकद्रव्यो यागगणः न तु संसृष्टैकरुद्र यागगणः न तु स एकरुद्र व्यको यागः अशुद्धं लिखितम् इति सिद्धांत सिद्धये तत्पदं संसृष्ट शब्दोक्तैः एकद्रव्यपरं न भवति किन्तु दध्यादि अनेकद्रव्या परम इत्युक्त्वा दध्यादेषु तद् इति पदं नपुंसक एकशेषवाक्य एकशेषैक वत् भावाभ्यां निर्व्यूढम् अथवा नपुंसकम् नपुंसकेन एकवच्चस्य अन्यतरस्यां नपुंसकमनपुंसकेन एकवच्चस्य अन्यतरस्याम् इति स्मरणात् नपुंसकानेक अभिप्रायम् इति युक्तम् एव तदिति नपुंसकैकवचनम्। एवं प्राजापत्यम् अपि द्रष्टव्यम् इति अभ्युच्चयत्वेन न तथोक्तं सर्वनाम्ना प्रक्रान्त परत्वयेव स्वारस्येन प्रक्रम्यमाण परामर्शित्वस्य अनन्यगतिकत्वात् द्रव्यविशेषस्यैव आकांक्षापूर्वकत्वेन संसृष्टमात्रस्य प्रजापतिसम्बन्ध अनर्हत्वात्। प्राजापत्येऽपि चित्रेष्टि याग इत्यादिवत् द्रष्टव्यम्। सर्वनाम्नां प्रक्रान्तपरत्वम् द्रव्यविशेषस्यैव आकांक्षापूर्वकत्वेन संसृष्टमात्रस्य प्रजापतिसम्बन्धानर्हत्वात् च न्यायतः तद्पदस्य दध्यादि अनेकपरत्वावश्यं भावे सति तदित्येकवचनोपात्तम् एकत्वं गुणे तु अन्याय्यकल्पना इति न्यायेन पाश बहुत्ववद् विवक्षितम् इति मुख्य हेतुकृत अनन्तरम् अथवा इति आरम्भाद् इति चेत् उच्यते। गुणे तु अन्यायकल्पना इति न्यायेन पाशबहुत्ववद् अविवक्षितम् इति मुख्य हेतुक्ति अनन्तरम् अथवा इति आरम्भात् इति चेत् उच्यते। अन्वेष्टव्यम् इत्यत्र नपुंसकम् अनुपुंसकेन इति एकशेषे सति तत्रैकस्मिन् अर्थ एकवचन रूपं कार्यं भवत् तद्विशेषणे नपुंसकसूत्र कृत एकशेष शब्दोक्तार्थवर्तिनि तदिति सर्वनामनि अपि भवति यथा अस्मदो द्वयोश्चेति सूत्रेण अस्मदर्थस्य एकत्वे द्वित्वे च बहुषु अर्थेषु इव बहुवचनं भवत् अस्मदर्थवर्तिनि क्रियापदेपि भवति इति वयं ब्रूमः इति। एतावता नपुंसकैकवचनं तत्र शिवयोः किं पुन्नपुंसको लिङ्गवचनानि यत् और तत् इति पदयोः समाधानं जातम्। शुक्लश्च शुक्ला च शुक्लं च वर्तत इति क्रियापदे अपि एकवचनं दृश्यते। तद्वत् सर्वनामनि अपि भवितुमर्हति। अत एव महाभाष्ये शुक्लश्च कम्बलः शुक्ला च बृहतिका शुक्लं च वस्त्रं तदिदं शुक्लं तानि इमानि शुक्लानि इति द्विविधे नपुंसकसूत्रोदाहरणे कृत
एकत्र भावमेव तत् इति पदं प्रथमोदाहरण विशेषणं कृतम्। एवं चित्रेष्टिवाक्येऽपि प्राजापत्य शब्दे नपुंसक प्रवृत्तौ तदर्थवर्तिनि तद इति पदे नपुंसकैकवचनं भवति इति तन्त्ररत्नाभिप्रायो वर्णितव्यः इति अभ्युचयेन। ये तत्र तन्त्ररत्ने तु उदाहरणे बहूनि सन्ति, दधि, घृत, मधु और किं वर्तते तण्डुलानि, तण्डुलम्। अत्र तु केवलं यत्तत्पदयोः शिवः शक्तिः उभौ वा इत्यभ्युच्चयत्वेन तद्वाक्यं योजनीयं। यदवा तदन्वेष्टव्यम् इत्यत्र सामान्याभिप्रायेण तदिति नपुंसकैकवचनं भविष्यति। यथा शुक्लेन वस्त्रेण, शुक्लेन कम्बलेन, न तेन शुक्लेन प्रयोगे तृतीयान्त एकतृतीय शुक्लपदे नपुंसका नपुंसक लक्षण विशेषाभावात् नपुंसक सूत्र अप्रवृत्ते शुक्लेन इति सामान्याभिप्राय नपुंसकैकवचनम्। एवमेव इयं शुक्लेन इति प्रयोगः पदमञ्जर्यां समर्थितः। शुक्लेन इति प्रयोगः पदमञ्जर्यां समर्थितः। शक्यं मञ्जलीभिः पातुं वाताः केतकगन्धयः। तथैव शक्यं मञ्जलिभिः पातुं वाताः केतकगन्धयः इत्यादयः प्रयोगाः उपलभ्यन्ते। यदवा तदन्वेष्टव्यम् इति दहराकाशान्तरवर्तिनि एव उपासना विधिरस्तु दहराकाशोपासनाविधिस्तु तदाक्षिप्तो लभ्यते। विश्वजित् सर्वपृष्ठो अतिरात्रो भवति इत्यत्र पृष्ठगत सर्वता विधि आक्षिप्य इव पृष्ठविधिः न हि दहराकाशमनुपासीनः तदन्तरवर्तित्वेन अन्यद् उपासितुं शक्नोति। अथवा यत्र चतुःपञ्च षट् हेतवः दीयन्ते अस्मिन् दहरविद्या प्रकरणे अथ इहात्मानं मननुविद्य व्रजन्ति एतांश सत्यकामान् तेषां सर्वेषु लोकेषु कामचारो भवति इति वाक्यं फलविशेष विशिष्टोपासना विधायकं तम तथा आत्मानम् इति दहराकाशस्य सत्यान् कामान् इति तदन्तरवर्तिनः परमप्रेमास्पदतया सकलभोग्यसमानस्य परमानन्दचोपास्यत्वेन निर्देशो अस्तु इति न काचित् न्यूनता। ये तदन्वेष्टव्यम् इति अस्य अर्थान्तराणि एतावता प्रतिपादितानि। इतः अग्रे श्वः अध्येष्यामः, श्वः विचारयिष्यामः। ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने। ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानन्दघनस्वात्म परमार्थावासिने। प्रणम्यन्ते स्वामी जी। नारायण नारायण ओम नमो भगवते नारायण।